नवाक्षरी। अस्य श्री नवाक्षरी महामन्त्रस्य मार्कण्डेय ऋषिः, जगदीश्चन्दः, दुर्गा लक्ष्मी सरस्वती देवता, ह्रां बीजं नाभौ, ह्रीं शक्तिगुह्ये, ह्रूं कीलकं पादयोः, दुर्गा लक्ष्मी सरस्वती प्रसादसिद्ध्यर्थे जपे विनियोगः। ह्रां नित्याधिभीषडङ्गन्यासः भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। मातर्मे मधुकैटभग्निमैष प्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनवदेहे चण्डमुण्डाद्दिनी निःशेषीकृतरक्तबीजतनुजे नित्ये निशुम्भापहे शुम्भध्वंसिनि संहरासुदीतं दुर्गे नमस्तेऽम्बिके। पञ्चपूजामन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे रङ्ग्यासः भूर्भुवस्वरोमिति दिग्विमोगः। पञ्चपूजा गुह्यादिगुह्यगोप्त्रीत्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी तत्प्रसादान्मयि स्थिरा।